ಮುನಿತ್ರಯಂ ನಮಸ್ಕೃತ್ಯ ತದುಕ್ತಿಃ ಪರಿಭಾವ್ಯ ಚ ವೈಯಾಕರಣ ಸಿದ್ಧಾಂತ ಕೌಮುದೀಯಂ ವಿರಚ್ಯತೆ. ಅಗ್ರೆ ಕಿಂ ಸೂತ್ರಂ ವರ್ತತೆ? ವೃದ್ಧಿರೇಚೀತಿ ಸೂತ್ರಂ ಅಭವತ್ ಇತಿ ಮನ್ನೆ. किं भोः वृद्धिरेचि इति सूत्रस्य व्याख्यानम् अभवत् खलु? अनन्तरं सूत्रम् एत्येदत्यूट्सु इति खलु? एत्येदत्यूट्सु इति इदं ಏಕಪದಾತ್ಮಕಂ ಸೂತ್ರಮಿದಂ. ಏತ್ಯೇದತ್ಯೂಟ್ಸು ಇತಿ ತತ್ರ ಏವಂ ವಿಗ್ರಹವಾಕ್ಯಂ ಭವತಿ. ಏತಿಶ್ಚ ಏದತಿಶ್ಚ ಏತಿಶ್ಚ ಏದತಿಶ್ಚ ಊಟ್ಚ ಏತ್ಯೇದತ್ಯೂಟಃ. ಏತಿಶ್ಚ ಏಧತಿಶ್ಚ ಊಟ್ಚ ಏತ್ಯೇದತ್ಯೂಟಃ ತೇಷು ಏತ್ಯೇದತ್ಯೂಟ್ಸು ಇತಿ ವಿಗ್ರಹವಾಕ್ಯಂ ಭವತಿ. ತತ್ರ ಏತಿ ಇತ್ಯುಕ್ತೆ ಇಣ್ಗತೌ ಧಾತುಃ ಇತ್ಯರ್ಥಃ. ಏವಮೇವ ಏಧತಿ ಇತ್ಯುಕ್ತೆ ಏಧವೃದ್ಧೌ ಇತಿ ಕಶ್ಚನ ಧಾತುಃ. ಏವಮೇವ ಊಟ್ ಇತ್ಯುಕ್ತೆ ಕಶ್ಚನ ಆಗಮಃ ಆಗಾಮಿ ವಕ್ಷ್ಯತೆ. तत्र ऊट् इति कश्चन आगमः इति अग्रे आगच्छति. एवञ्च एति एधति इत्युक्ते एति इत्यस्य इण्गतौ धातुः इत्यर्थः इत्युक्तवन्तः. तत् कथमित्युक्ते यत्र इण्गतौ धातोः अपेक्षा वर्तते तत्र एवमेव सर्वत्र धातूनाम् अपेक्षा वर्तते चेत् तदा एवं व्यवहारः भवति. तत्र इक्ष्टिपौ धातुनिर्देशे इति कश्चन वार्तिकः वर्तते. इक्ष्टिपौ धातुनिर्देशे इति तत्र किं वक्ति? धातोः इक् इति कश्चन प्रत्ययः, तिप् इति प्रत्ययः, तस्य संयोजनं कृत्वा तत्र प्रयोगः भवति इति. एवञ्च इण् धातोः यद्यपि इण् धातोः तिप् इति प्रत्ययः भवति चेत् ष्टिप् इति ष्टिप् प्रत्यये षकारस्य एवं पकारस्य च अनुबन्धेन लोपः भवति. अनन्तरं ति इति तत्र तिष्ठति. तथा एचोयवायावः नैव सार्वधातुकार्धधातुकयोः इति गुणः भवति. ई इत्यस्य ये भवति एति इति रूपं भवति. एवं एधति इत्यत्रापि एध धातोः ति प्रत्यये सति ष्टिप् प्रत्यये सति एधति इति रूपं सिद्ध्यति इत्यभिप्रायः. कुतः तत्र किं वक्ति? सूत्रार्थे किं वक्ति इत्युक्ते तत्र सूत्रार्थे आद्गुणः इत्यनेन सूत्रेण आत् इत्यनुवर्तते. एवं वृद्धिरेचि इति सूत्रेण एचि इत्यनुवर्तते. एवञ्च तत्र किं वक्ति? अवर्णात् इण्गतौ धातौ परे एधवृद्धौ धातौ परे ऊट् च परे वृद्धिः एकादेशः स्यात्. एकपूर्वपरयोः इति अनुवृत्तं वर्तते. तथा च वृद्धिः एकादेशः स्यात् इति. तत्र सर्वत्रापि इण्गतौ धातौ परे इत्यादि इण्गतौ धातौ एवं एधवृद्धौ धातौ इति यदि वदामः गौरवं भवति. गौरवः एवं वदामः चेत् इण्गतौ धातौ परे एधवृद्धौ धातौ परे इति तत्र गौरवं स्यात्. तन्माभूदिति तत्र इक्ष्टिपौ धातुनिर्देशे इति नियमानुसारेण तिपानिर्देशः क्रियते. एति एधति इति एति इत्यस्य अभिप्रायः कः? इण्गतौ धातौ परे इत्येव अर्थः एति इत्यस्य. एवं एधति इत्यस्य
एधवृद्धौ धातौ परे इत्येव अर्थः तादृशनिर्देशः क्रियते तथा च इदानीं लाघवं भवति नो चेत् इण्गतौ धातौ परे इति यदि सूत्रे निर्देशं कुर्मः तर्हि गौरवं स्यात् अतः एति एधति इति ष्टिपानिर्देशः कृतः वर्तते इत्यभिप्रायः तथा च सूत्रार्थः इदानीं कः भवति अवर्णात् इण्गतौ धातौ परे अर्थात एति एधति परे अर्थात इण्गतौ धातौ परे एधवृद्धौ इति धातौ परे ऊच्च परे वृद्धिः एकादेशः स्यात् इति सूत्रार्थः भवति अत्र अवशिष्टः किम् इत्युक्ते अवशिष्टं विशेषणं विद्यते एचि इत्यस्य कुत्र अन्वयः इति एचि इति एचि वृद्धिरेचि इति सूत्रेण एचि इत्यनुवृत्तं खलु अतः एचि इत्यस्य कुत्र अन्वयः इत्युक्ते तत्र एति एधति ऊट् इत्येतेषामपि समासः कृतः वर्तते समासः तथा च समासः यदा कुर्मः तदा तत्र केवलं मध्ये अन्वयः कथं भवति समस्तस्यापि पदस्य अन्वयः भवति अर्थात एचि इति एत्येदत्यूट्सु इत्यस्य विशेषणं वर्तते एत्येदत्यूट्सु इति परन्तु एचि इति एत्येदत्यूट्सु इत्यस्य विशेषणं भवति चेत् तदा कश्चन नियमः वर्तते सम्भवव्यभिचाराभ्यां स्याद्विशेषणम् अर्थवत् इति स्याद्विशेषणम् अर्थवत् अर्थात यदि मनसि न तिष्ठति चेत् लिखन्तु सम्भवव्यभिचाराभ्यां स्याद्विशेषणम् अर्थवत् इति सम्भव इत्युक्ते सत्ता इत्यर्थः सत्ता नाम भूसत्तायामिति यः अर्थः विद्यते सत्ता स एव अर्थः तथा च सत्ता सम्भव नाम सत्ता इत्यर्थः व्यभिचारः नाम अभावः इत्यर्थः व्यभिचार नाम तत्र सम्भवव्यभिचाराभ्यां नाम सत्ता अभावाभ्याम् इत्यर्थः वर्तते तथा च सम्भवव्यभिचाराभ्यां स्याद्विशेषणमर्थवत् इति इदानीं यदि अस्य नियमस्य उदाहरणं दास्यामि तदा स्पष्टीभविष्यति पश्यन्तु इदानीं वह्निः वर्तते वह्निः अहं वदामि वह्निम् आनय इति अग्निम् आनय इति वदामि अग्निम् आनय इति यदा वदामि तदा किञ्चित् विशेषणं दास्यामि अहं किमिति तत्र उष्णम् अग्निम् आनय इति वदामि अहं तत्र अग्नौ औष्ण्यरूपविशेषणं दत्तं वर्तते मया तथा च तदा किं भवति तत्र औष्ण्यरूपविशेषणं तत्र उष्णम् इति यत् पदं दत्तं मया तत् सार्थकं वा चारितार्थ्यं वा तत् न कुतः इत्युक्ते तत्र वह्नौ तावत् औष्ण्यस्य सर्वदा सत्ता वर्तते सर्वदा सम्भवः वर्तते तत्र सर्वदा सम्भवः अर्थात् सर्वदापि सत्ता वर्तते तत्र व्यभिचारः अर्थात् अभावः नास्ति परन्तु यदि एवं मन्यतां यदि अग्निः शीतमपि स्यात् यदा कदापि यदि शीतम् अपि स्यात् चेत् तदा अहं वदामि शीतं वह्निं मा आनय उष्णं वह्निम् आनय उष्णमग्निम् आनय इति यदि वदामि तदा सार्थकं स्यात् परन्तु तत्र औष्ण्यं तावत् सर्वदा अपि वर्तते एव वह्नौ तथा च सत्ता वर्तते व्यभिचारः नास्ति तत्र व्यभिचारः नाम अभावः नास्ति अतः उष्णम् इति उष्णं वह्निम् उष्णम् अग्निम् इत्यत्र औष्ण्यरूपविशेषणं सार्थकं न भवति सम्भवव्यभिचाराभ्यां स्याद्विशेषणम् अर्थात् व्यभिचारः अपि यदा कदापि भवति चेत् तदा तादृशविशेषणं सार्थकं स्यात् इदानीं समीचीनम् उदाहरणं दास्याम्यहम् इदानीं जलमानय इति वदामि जलम् आनय
तत्र वदामि शीतं जलम् आनय इति। इदानीं शीतं जलम् इत्यत्र शैत्यरूपविशेषणं जले दत्तं वर्तते, तत् सार्थकं वा किं न सार्थकं वा? शीतं जलम् आनय इत्यत्र शैत्यरूपविशेषणं जले सार्थकं वा? सार्थकमेव। कुतः इत्युक्ते तत्र शैत्यं तावत् सम्भवः, अर्थात् सर्वदा विद्यते, सत्ता, जले शैत्यं सत्ता वर्तते। यदा कदापि अहं यदि स्वास्थ्यं समीचीनं न भवति चेत् उष्णजलस्य पानम् आवश्यकम् इति जलम् अग्नेः उपरि संस्थाप्य तत्र उष्णं करोमि चेत् तदा किं भवति? जलम् उष्णमपि भवति। तथा च व्यभिचारः, शैत्यस्य जले व्यभिचारः अपि वर्तते। सत्यं खलु? सत्यं। तथा च तत्र संभवः अपि वर्तते, व्यभिचारः अपि वर्तते इति कृत्वा जले शैत्यरूपविशेषणम् अर्थात् शीतं जलम् आनय इति यदि वदामि तत्र शैत्यरूपविशेषणं सार्थकं भवति। अत एव सम्भवव्यभिचाराभ्यां स्याद्विशेषणम् अर्थवत् इति वदन्ति। अर्थवत् भवति इति, अर्थात् प्रयोजनवत्। अर्थवत् इत्युक्ते प्रयोजनवत् भवति इत्यभिप्रायः। तथा च अत्रापि प्रकृते तावत् एचि इत्यस्ति। एचि इति विशेषणं सार्थकमेव भवति। कुत्र सार्थकं भवति इत्युक्ते ऊट् इत्यत्र अन्वयः न भवति। एचि इत्यस्य तत्र एत्येदत्यूट्सु इत्यस्य विशेषणं भवति एचि इति। तत्र ऊट् इत्यस्य विशेषणं न भवति। कुतः? ऊट् तावत् ऊकारः आदौ वर्तते, अतः ऊकारस्य आदौ विद्यमानत्वात् तत्र एच्त्वं नास्ति, अतः तत्र विशेषणं न भवति। अपि तु इणगतौ धातोः एवं एदवृद्धौ इति धातोश्च विशेषणं भवति। कुतः इत्युक्ते इणगतौ धातौ अपि तत्र एति इतः यन्ति इत्यस्ति। तत्र एकारस्य सत्ता वर्तते। एति इत्यत्र एकारस्य सत्ता संभवः वर्तते। इतः इत्यत्र एकारस्य व्यभिचारः वर्तते। सत्यं खलु? एति इतः यन्ति इत्यत्र एति इति प्रथमपुरुष एकवचने तावत् तत्र एकारस्य सत्ता वर्तते। अनन्तरम् इतः इत्यत्र तावत् द्विवचने तावत् तत्र व्यभिचारः वर्तते। अतः तत्र एचि इति विशेषणं सार्थकं भवति। सम्भवव्यभिचाराभ्यां स्याद्विशेषणम् अर्थवत् इति तत्र समीचीनं भवति एचि इति। परन्तु अत्र एचि इति विशेषणं वर्तते। एत्येदत्योः इत्यस्य विशेषणं वर्तते इति कृत्वा यद्यपि विशेषणं भवति चेत् किं कर्तव्यं? येन विधिस्तदन्तस्य इति परिभाषया तदन्तविधिः तत्र वक्तव्यं। परन्तु अत्र एचि इति अल्ग्रहणं कृतं वर्तते। अल्ग्रहणं तथा च यत्र अल्ग्रहणं क्रियते तत्र यस्मिन् विधिस्तदादावल्ग्रहणे इति भवति। यत्र सप्तम्यन्ततया अल् ग्रहणं कृत्वा विशेषणं कुर्मः तत्र तावत् किं भवति? तत्र आदौ इति वक्तव्यं। तथा च किं वक्ति? इदानीम् अवर्णात् एजाद्योः इति, एत्येदत्योः इति। तत्र ऊट् इत्यस्य यदि एजाद्योः इति विशेषणं भवति चेत् तत्र सार्थक्यं नास्ति। अतः तत्र किं करोति? एत्येदत्योः इति द्विवचनम् आश्रियते। तथा च एजाद्योः एत्येदत्योः ऊठि च परे वृद्धिः एकादेशः स्यात् इति सूत्रार्थः सम्पद्यते इदानीं। तथा च अस्य उदाहरणं भवति उपएति इति। उपएति उप इत्यत्र पकारोत्तर अकारः वर्तते, अवर्णः।
ಏತಿ ಇತ್ಯತ್ರ ಏಜಾದಿಃ ಇಣ್ಗತೌ ಧಾತುಃ ವರ್ತತೆ ಅನಯೋಃ ಅರ್ಥಾತ್ ಏಕಾದೇಶಃ ಅರ್ಥಾತ್ ಅಸ್ಮಿನ್ ಸ್ಥಾನೆ ಅಕಾರ ಏಕಾರಯೋಃ ಸ್ಥಾನೆ ಅನಯೋಃ ಸ್ಥಾನೆ ತಾವತ್ ವೃದ್ಧಿಸಂಜ್ಞಕ ವರ್ಣಃ ನಾಮ वृद्धिसंज्ञकवर्णः नाम ऐकारः आदेशः भवति तथा च उपैति इति रूपं सिद्ध्यति एवमेव उपैधते उपएधते इत्यवस्थायाम् उपएधते इत्यत्र तत्र किं करोति उप इत्यत्र अकारः पकारोत्तर अकारः एधते इत्यत्र एकारः ಏಜಾದಿಃ ಏಧವೃದ್ಧೌ ಧಾತುಃ ವರ್ತತೆ ಇತಿ ಕೃತ್ವಾ ಅನಯೋಃ ಅರ್ಥಾತ್ ಅಕಾರ ಏಕಾರಯೋಃ ವೃದ್ಧಿಃ ಏಕಾದೇಶಃ ಅರ್ಥಾತ್ ವೃದ್ಧಿಃ ಏಕಾದೇಶಃ ನಾಮ ವೃದ್ಧಿಸಂಜ್ಞಕವರ್ಣಃ ಐಕಾರಃ ಆದೇಶಃ ಭವತಿ ಇತ್ಯಭಿಪ್ರಾಯಃ ತಥಾ ಚ उपैधते इति रूपं सिद्ध्यति एवमेव प्रष्टौहः अत्र प्रष्ट ऊहः इत्यत्र ऊहः इत्यत्र ऊकारः ऊट् आगमः वर्तते तथा च प्रष्ट इत्यत्र टकारोत्तर अकारस्य उकारस्य च स्थानसाम्यात् अकार उकारयोः अर्थात् अकारस्य कण्ठस्थानम् उकारस्य ओष्ठस्थानं वर्तते अनयोः वर्णयोः एकः वृद्धिसंज्ञकः वर्णः नाम औकारः आदेशः भवति औकारः आदेशः यदा भवति तदा प्रष्टौहः इति रूपं सिद्ध्यति इत्यभिप्रायः परन्तु अत्र यद्यपि भवता एव प्रश्नः कर्तव्यः आसीत् परन्तु न कृतवन्तः कः प्रश्नः वदन्तु वक्तुं शक्यते वा प्रश्नः अत्र यद्यपि प्रश्नः स्यात् अयि भो उप एति इत्यवस्थायां पूर्वसूत्रेणैव वृद्धिरेचि इति पूर्वसूत्रेणैव तत्र वृद्धिः स्यात् कुतः आत् एचि परे वृद्धिः एकादेशः तत्र तु वृद्धिः नाम तत्र शब्दो वा भवतु धातुः वा भवतु सर्वस्यापि एकारे अर्थात् एच् परे वृद्धिः तत्र विधीयते तथा च पूर्वसूत्रेणैव तत्र वृद्धिः स्यात् तत्कथम् अनेन सूत्रेण उच्यते किमर्थम् इदं सूत्रम् आरब्धं व्यर्थं खलु इदं सूत्रम् इति प्रश्ने एवमेव उपएधते इत्यत्रापि प्रष्टौहः इत्यत्र सार्थक्यं वदामः कथञ्चित् परन्तु उपैति उपैधते इत्यत्र तावत् वृद्धिरेचि इत्यनेनैव सूत्रेण तत्र किं भवति वृद्धिः भवति तथा च किमर्थम् इदं सूत्रम् आरब्धं वर्तते व्यर्थं खलु इति चेत् भोः पश्यन्तु अत्र अपरमपि सूत्रं विद्यते येङि पररूपम् इति सूत्रं विद्यते येङि पररूपम् इति सूत्रे किं वक्ति येङादौ धातौ परे पररूपम् एकादेशः स्यात् इति वक्ति तत्र येङादौ धातौ परे अवर्णात् येङादौ धातौ परे पररूपम् एकादेशः स्यात् इति तत्र वक्ति परन्तु यदि वृद्धिरेचि इति सूत्रं पश्यामः वृद्धिरेचि इत्यत्र इदानीम् उदाहरणं पश्यामः तत्र कृष्ण एकत्वम् इत्यस्ति कृष्ण एकत्वम् इत्यत्र तत्र येङि पररूपम् इति सूत्रस्य तत्र अवकाशः विद्यते वा नास्ति तत्र कुतः धातौ परे येङादौ धातौ परे इत्युक्तवन्तः परन्तु एकत्वं कृष्ण एकत्वम् इत्यत्र तावत् एकत्वम् इति न धातुः तथा च तत्र येङि पररूपम् इत्यस्य अवकाशः नास्ति परन्तु वृद्धिरेचि इति सूत्रस्य अवकाशः वर्तते वृद्धिरेति इति इदानीम् उपएजते इत्यस्ति उपएजते इत्यवस्थायां तत्र वृद्धिरेचि इति सूत्रस्यापि तत्र अवकाशः वर्तते एवं येङि पररूपम् इत्यस्यापि अवकाशः वर्तते यदि तत्रापि वृद्धिरेचि इति स्यात्
अर्थात् तत्र प्रवृत्तिः स्यात् चेत् तर्हि येङि पररूपम् इत्यस्य अवकाशः एव न स्यात्। तथा च येङि पररूपम् इति सूत्रं निरवकाशसूत्रं स्यात्। निरवकाशः चेत् तदा किं भवति? अपवादः भवति। अपवादः अतः तथा च अपवादत्वात् तत्र किं भवति? तत्र येङि पररूपम् इति सूत्रमेव तत्र प्रवर्तते। येङि पररूपम् इति। तथा च एवञ्च अत्रापि इदानीं पश्यतु, उपयेति इत्यस्ति। उपयेति इति उपयेति इत्यत्र किं भवति? इदानीं येति इति धातुः वर्तते। तथा च वृद्धिरेचि इति इत्यस्य अपवादः वर्तते येङि पररूपम् इति। तथा च तेन सूत्रेण तत्र किं स्यात्? पररूपम् एव स्यात्। अतः परन्तु अस्माकं उपयेति इत्यत्र न पररूपम् इष्टं वर्तते, अपि तु वृद्धिः इष्टा वर्तते। अतः अत्र वृद्धिः भवितव्या इति कारणात् इदं सूत्रम् आरब्धं वर्तते एत्येदत्यूट्सु इति। अतः सार्थकमेव इत्यभिप्रायः। अवगतमिति मन्ये। एवमेव ऊट् परे इति वक्ति। ऊट् परे वृद्धिः विधीयते। कुतः इत्युक्ते इदं सूत्रं पररूपविधायकं यत् सूत्रं वर्तते येङि पररूपं, तस्य अपवादत्वेन विधीयते इदं सूत्रम्। एवमेव अपवादसूत्रं नाम इदानीं गुणसूत्रं तत्र प्रष्ट ऊहः इत्यवस्थायाम् आद्गुणः इति सूत्रेण गुणः स्यात्। अतः तन्माभूदिति इतं सूत्रम् आरब्धम् इति कृत्वा गुणस्यापि अपवादः, अर्थात् प्रष्टौहः इत्यंशे गुणापवादः भवति। उपेति उपैधते इत्यंशे तावत् किं भवति? येङि पररूपम् इति पररूपस्य अपवादः भवति। अतः तत्र वृत्तौ उक्तवन्तः पररूपगुणापवादः इति। पररूपगुणापवादः। तथा च पररूपम् अपि बाधित्वा गुणः आगच्छति, तत्र वृद्धिः आगच्छति। एवं प्रष्टौहः इत्यत्र गुणं बाधित्वा वृद्धिः आगच्छति इत्यभिप्रायः। एवं येजाद्योः किम् इति। येजाद्योः किं? तत्र प्रश्नः क्रियते, भोः इण्गतौ धातौ परे एदवृद्धौ इति धातौ परे तत्र किं भवति? वृद्धिः भवति इति वदतु। किमर्थं येजाद्योः एत्येदत्योः इति वक्ति भवान् इति चेत्, सत्यं भोः, तथापि तत्र उप इतः इत्यस्ति। येति इतः, तत्र येति इतः इत्यत्र तत्र न अस्माकं वृद्धिः अपेक्षिता। वृद्धिः न तत्र भवितव्या। उप इतः यदि एवमेव इण्गतौ धातौ परे अवर्णात् इण्गतौ धातौ परे इति वदामः, तर्हि इतः इत्यत्रापि इण्गतौ धातुः परे वर्तते इति कृत्वा तत्रापि किं स्यात्? वृद्धिः स्यात्। तन्माभूत् इति इत्येतदर्थं तत्र येजाद्योः इत्युक्तवन्तः। एवमेव येधवृद्धौ धातावपि एवमेव मा भवान् प्रा इदिदत् इत्यस्ति। प्रा इदिदत्, तत्र प्रा इदिदत् इत्यवस्थायां यद्यपि येधधातुः स्वाभाविकतया येच् वर्णः वर्तते तत्र, अथापि मा इत्यस्य योगे तावत् यद्यपि ऐधिदत् इति रूपं भवति, ऐधिदत् इत्यत्र आट् आगमः भवति, आटश्च इति। सः आट् यदि गच्छति चेत् मा इति नमाङ् योगे इति सूत्रेण तत्र आट् गच्छति, तदा इधिदत् इति रूपं भवति इति धातुप्रकरणे आयाति तत्र वक्ति। तथा च इधिदत् इत्यवस्थायां मा भवान् इदिदत् प्रा इदिदत् इत्यस्ति। प्रा इदिदत् इत्यत्र येधवृद्धौ धातुः वर्तते, येधवृद्धौ धातुः। तथा च येधवृद्धौ धातुः वर्तते इति कृत्वा तत्र इधिदत् इत्यवस्थायां प्रा इधिदत् इत्यवस्थायां तत्रापि वृद्धिः स्यात्। परन्तु तत्र वृद्धिः अस्माकं न इष्टा, परन्तु तत्र गुणः एव इष्टः वर्तते। तथा च तत्र वृद्धिः न स्यात् इत्येतदर्थं किम् उक्तवन्तः? तत्र
येजाद्योः इति, परन्तु अत्र येधवृद्धौ धातौ परे विद्यमानत्वेपि तत्र येजादित्वं नास्ति इति कृत्वा तत्र वृद्धिः न भवति, अपि तु गुणः एव आगच्छति इत्यभिप्रायः भवतु नाम। अनन्तरं वक्ति तत्र अनन्तरं किं विद्यते, किञ्चित् अधिकव्याख्यानं विद्यते तत्र। पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इत्यादि तत्र व्याख्यानं विशेषव्याख्यानं वर्तते, अतः अद्य न भवति, श्वः कुर्मः। भवतु। व्यासाय भवनाशाय श्रीशाय गुणराशाय शुद्धविद्याय मध्वाय च नमो नमः। भवतु। विठोबाचार्याः आगतवन्तो वा?